अनघं वामनं शौरिं गोविन्दं पुरुषोत्तमं वासुदेवं हृषीकेशं माधवं मधुसूदनं दामोदरं पद्मनाभं केशवं गरुडध्वजं गोविन्दम् अच्युतं कृष्णम् अनन्तम् अपराजितम् अधोक्षजं जगद्बीजं सर्गस्थित्यन्तकारिणम् अनादिनिधनं विष्णुं देवदेवं त्रिविक्रमं नारायणं चतुर्बाहुं शङ्खचक्रगदाधरं पीताम्बरधरं सौम्यं वनमालाविभूषितं श्रीवत्सवक्षसं श्रीशं श्रीधरं श्रीपतिं हरिम् उपेन्द्रं देवकीसूनुं प्रणमामि रमापतिं कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। नमस्तुभ्यं जगन्नाथ देवकी तनय प्रभो वसुदेवात्मजानन्त यशोदानन्दवर्धन गोविन्द गोकुलाधार गोपीकान्त नमोऽस्तु ते। श्रीकृष्णाय नमः। श्रीकृष्णार्पणमस्तु।